श्रीरामरक्षास्तोत्रम् ॐ श्रीगणेशाय नमः ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवताम् अनुष्टुप्छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकम् श्रीरामचन्द्रप्रीत्यर्धे श्रीरामरक्षास्तोत्रजपे विनियोगः ध्यानम् ध्याये दाजानुबाहुं बद्ध बद्धपद्मासनस्तं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नम् वामां कारुढसीतामुखकमलमिलल्लोचनं नीरदाभं नानालङ्कारदीप्तं ददतमुरुजटामण्डलं रामचन्द्रं स्तोत्रं चरितं रघुनाथस्याशतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामकुटमण्डितं सासितूनधनुर्भानफानिं नक्तं चरान्तकं वलीलया जगत्प्रातुमाविर्भूतमजं विभुं रामरक्षां पटेत् प्राज्ञः पापग्नीं सर्वकामदाम् मे मेरागवः पातु फालं दशरदात्मजः कौसल्येयो दृसौ पातु विश्वामित्रः प्रियस्रुती ग्रानं पातु मकत्राता पातुमकत्रातामुखं सौमित्रिवत्सलः जिह्वां विद्यानिदिः पातु कण्ठं भरतवन्दितः स्कन्दौ दिव्यायुदः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्नजित् मद्यं पातु सीनाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु हनुमत्प्रभुः ऊरूरगोत्तमः पातु रक्षः कुलविनाशकृत् जानुनीसेतु कृत् पातु पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणस् धर्मचारिणः न द्रष्टुमपि सक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्मुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनामाग्निरक्षितं यः कण्ठे दारये तस्या करस्ता सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् हव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यदा स्वप्ने राम रक्षामिहां हरं तदा लिखितवान् प्राप्तः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामः श्रीलोकानां रामः श्रीमान्सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविसालाक्षौ क्षीरकृष्णाजिनाम्बरौ फलमूलाचिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरदस्रयितौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठः सर्वधनुष्ठताम् रक्षः कुलनिहन्तारौत्रायेतां नो रगोत्तमौ आत्तसद्यदनुषा विसृष्पुसावक्षया सुगनसङ्गिसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पदि सदैव गच्छतां सन्नद्धः कवची कड्गी चापबानधरो युवा कश्चन्मनोदरन्नाश्च रामः पातु स लक्ष्मणः रामोदासरदिस्सूरो लक्ष्मणानुचरो बली काकुत्सः पुरुषः पूर्णः कौसल्येयोरगोत्तमः वेदान्तवेद्यो यज्ञे सह पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपि नित्यं मद्व्यक्तं श्रद्धयान्वितः अश्वमेदादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नाम बिद्धिवैर्णते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं संकरुणार्णवं धुननिधिं विप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरदतनयं श्यामलं सान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दनराम राम श्रीराम रामभरताग्रज राम राम श्रीराम रामरणकर्कश राम राम श्रीरामशरनं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसां गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालुर् ज्ञान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्या वामे च जनकात्मजा उरुतो मारुतिर्यस्या तं वन्दे रघुनन्दनं लोकाभिरामं बनरङ्गधीरं राजीवनेत्रं रघुवंशनाथम् कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं वरिष्ठं वातात्मजं वानरयुधमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं मर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमनिः सदा विजयते रामं रमे संभजे रामेणाभियतानि सा च रचमो रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरा श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीभुदकौशिकमुनिविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्